महामागे श्रीपेटे दुरपूजिते चंगुचक्रगदाहस्ते महालक्ष्मी नमोस्तुते नमस्ते गरुडारूढे गोलासुरभयङ्करी सर्वभावहरे देवी महालक्ष्मी नमोस्तुते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुर्गे हरे देवी मुक्ति वन्द्रमूर्ति हदा देवी महालक्ष्मी नमोस्तुते शूलसूक्ष्म महारौद्रे महाशक्ति महोदरे महाभावहरे देवी महालक्ष्मी नमोस्तुते पद्मासनिस्थे देवी परब्रह्मस्वरूपिणी परमेही जगन्माता महालक्ष्मी नमोस्तुते श्वेतांबरधरे देवी नानालंकारभूषिते जगत्तिदे जगन्माता महालक्ष्मी नमोस्तुते महालक्ष्मी आटकं स्तोत्रं यप्पटे भक्तिवानरः सर्वयज्ञमाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पडे नित्यं महापापविनाशनं द्विकालं यप्पडे नित्यं धनधान्यसमन्वितः त्रिकालं यप्पडे नित्यं महाशत्रुविनाशनम्